श्री विष्णु अष्टोत्तर शतनाम स्तोत्रम्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं। जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं सर्वसौख्यं महासौख्यं सांख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगीसंजितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्कायकर्मभिः। नाम्नां सतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां सतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः। नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं। जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं। श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं सर्वसौख्यं महासौख्यं सांख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगीसंजितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्कायकर्मभिः। नाम्नां सतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां सतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं। वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं सर्वसौख्यं महासौख्यं सांख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगीसंजितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्कायकर्मभिः। नाम्नां सतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां सतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः। नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं। सर्वसौख्यं महासौख्यं सांख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगी संजितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्कायकर्मभिः। नाम्नां सतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां सतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः। नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं सर्वसौख्यं महासौख्यं सांख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगी संजितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं। नमामि निखिलं नित्यं मनोवाक्कायकर्मभिः। नाम्नां सतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां सतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः। नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं। जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं सर्वसौख्यं महासौख्यं सांख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगीशं जितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्कायकर्मभिः। नाम्नां सतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां सतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः। नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं। जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं सर्वसौख्यं महासौख्यं सांख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगीसंजितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्कायकर्मभिः। नाम्नां सतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां सतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः। नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं। जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं सर्वसौख्यं महासौख्यं सांख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगीसंजितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्कायकर्मभिः। नाम्नां सतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां सतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः। नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं सर्वसौख्यं महासौख्यं सांख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगीशं जितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्कायकर्मभिः। नाम्नां सतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां सतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः। नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं सर्वसौख्यं महासौख्यं। साङ्ख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगी संजितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं मनोवाक्कायकर्मभिः। नाम्नां शतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां शतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः। नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्। नमाम्यहं हृषीकेशं केशवं मधुसूदनं सूदनं सर्वदैत्यानां नारायणं नामयं जयन्तं विजयं कृष्णम् अनन्तं वामनं तथा विष्णुं विश्वेश्वरं पुण्यं विश्वात्मानं सुरार्चितम् अनघं त्वघहर्तारं नारसिंहं श्रियः प्रियं श्रीपतिं श्रीधरं श्रीदं श्रीनिवासं महोदयं श्रीरामं माधवं मोक्ष क्षमारूपं जनार्दनं सर्वज्ञं सर्ववेत्तारं सर्वेशं सर्वदायकं हरिं मुरारिं गोविन्दं पद्मनाभं प्रजापतिम् आनन्दज्ञानसम्पन्नं ज्ञानदं ज्ञानदायकम् अच्युतं सबलं चन्द्र वक्त्रं व्याप्तपरावरं योगेश्वरं जगद्योनिं ब्रह्मरूपं महेश्वरं मुकुन्दं चापि वैकुण्ठम् एकरूपं कविं ध्रुवं वासुदेवं महादेवं ब्रह्मण्यं ब्राह्मणप्रियं गोप्रियं गोहितं यज्ञं यज्ञाङ्गं यज्ञवर्धनं यज्ञस्यापि च भोक्तारं वेदवेदाङ्गपारगं वेदज्ञं वेदरूपं तं विद्यावासं सुरेश्वरं प्रत्यक्षं च महाहंसं शङ्खपाणिं पुरातनं पुष्करं पुष्कराक्षं च वराहं धरणीधरं प्रद्युम्नं कामपालं च व्यासध्यातं महेश्वरं सर्वसौख्यं महासौख्यं साङ्ख्यं च पुरुषोत्तमं योगरूपं महाज्ञानं योगी संजितप्रियम् असुरारिं लोकनाथं पद्महस्तं गदाधरं गुहावासं सर्ववासं पुण्यवासं महाजनं वृन्दानाथं बृहत्कायं पावनं पापनाशनं गोपीनाथं गोपसखं गोपालं च गणाश्रयं परात्मानं पराधीशं कपिलं कार्यमानुषं नमामि निखिलं नित्यं। मनोवाक्कायकर्मभिः। नाम्नां सतेनापि तु पुण्यकर्ता यः स्तौति विष्णुं मनसा स्थिरेण स याति लोकं मधुसूदनस्य विहाय दोषानिह पुण्यभूतः। नाम्नां सतं महापुण्यं सर्वपातकशोधनम् अनन्यमनसा ध्यायेत् जपेद्ध्यानसमन्वितः। नित्यमेव नरः पुण्यं गङ्गास्नानफलं लभेत्। तस्मात्तु सुस्थिरो भूत्वा समाहितमना जपेत्।